ओम अथ श्री गोपाल सहस्रनाम स्तोत्रम आरंभिक माहात्म्यम। श्री पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शंकरं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैर्ब्रह्मा विष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर। आश्चर्यमिदमत्यन्तं जायते मम शंकर तत्प्राणेश महाप्राज्ञ संशयं छिन्धि शंकर। श्री महादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरानने। स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्मात् यत्नेन गोपयेत्। इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघ माणिक्यं तुरंगम गजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेऽहं संप्रवक्ष्यामि शृणुष्वा प्रिये। योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीगंगाद्रवरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका महामूढ़ा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः। निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालं रूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरेचिका तया सार्धं वचः कृत्वा ततो जातो महीतले। संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनं गौरतेजो विनायस्तु श्यामतेजः समर्चयेत्। जपेद्वा ध्यायते वापि स भवेत् पातकी शिवे स ब्रह्महासुरापि च स्वर्णस्तेयी च पंचमः एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी। तस्माज्ज्योतिरभूद्वेधा राधा माधव रूपकं तस्मादिदं महादेवी गोपाले नैव भाषितं। दुर्वाससो मुनेर्मोहे कार्तिक्यां रासमण्डले
ततः पृष्टवती राधा संदेहं भेदमात्मनः निरञ्जनात् समुत्पन्नं मयाधीतं जगन्मयी। श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च। ततो नारदतः सर्वं विरला वैष्णवास्तथा कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः। शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद् यत्नेन गोपयेत्। ओम अस्य श्री गोपाल सहस्रनाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं माया शक्तिः चंद्रः कीलकं श्री कृष्णचंद्र भक्ति रूप फल प्राप्तये श्री गोपाल सहस्रनाम स्तोत्र जपे विनियोगः। अथवा ओम ऐं क्लीं बीजं श्रीं ह्रीं शक्तिः श्री वृंदावन निवासः कीलकं श्री राधा प्रिय परब्रह्मेति मंत्रः धर्माधिचतुर्विध पुरुषार्थ सिद्ध्यर्थं जपे विनियोगः। अथ करन्यासादयः ओम क्लां अंगुष्ठाभ्यां नमः ओम क्लीं तर्जनीभ्यां नमः ओम क्लूं मध्यमाभ्यां नमः ओम क्लैं अनामिकाभ्यां नमः ओम क्लौं कनिष्ठिकाभ्यां नमः ओम क्लः करतलकरपृष्ठाभ्यां नमः ओम क्लां हृदयाय नमः ओम क्लीं शिरसे स्वाहा ओम क्लूं शिखायै वषट् ओम क्लैं कवचाय हुम् ओम क्लौं नेत्रत्रयाय वषट् ओम क्लः अस्त्राय फट्। अथ ध्यानम् कस्तूरी तिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकङ्करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूड़ामणिः फुल्लेन्दी वरकान्तमिन्दुवदनं बरहावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्यांगभूषं भजे। ओम ऐं क्लीं ह्रीं श्रीं ऋषिवाम देवाय नमः ओम ऐं क्लीं ह्रीं श्रीं ऋषिवाम देवाय नमः ओम ऐं क्लीं ह्रीं श्रीं ऋषिवाम देवाय नमः। ओम अथ श्री गोपाल सहस्रनाम स्तोत्रम्। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदान्तपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहूभर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः
गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावहः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्मदमर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायणशरीरोऽयं रामी रामः श्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधियता राधी राधा चित्तप्रमोदकः राधा रतिसुखोपेतो राधा मोहनतत्परः राधा वशीकरो राधा हृदयाम्भोजषट्पदः राधा लिङ्गनसम्मोहो राधा नर्तनकौतुकः राधा सञ्जातसम्प्रीतो राधा कामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डको दण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः दशभानुर्भवो भाविः काश्यपिः करुणानिधिः कोलाहलो हलीहाली हेली हलधरप्रियः राधा मुखाब्जमार्तण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणीप्रियः रोहिणी हृदयानन्दो वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्दवधो मलः नागो नवाम्भो विरुदो वीरः वरदो बली गोपथो विजयी विद्वान् शिपविष्टः सनातनः परशुरामवचोग्राही वरग्राही श्रगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिविघातकः द्वारकावासतत्त्वज्ञो हुताशनवरप्रदः यमुना वेगसंहारी नीलाम्बरधरः प्रभुः विभुः शरासरो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो दक्षो वंशविनाशनः वामनो वामनीभूतो वामनो वामनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामबद्धाह्वयीशमी भक्तानुकारी भगवान् केशवो चलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान्
कंस मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कंदर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशीकंशवधोमरः माधवो मधुहा माध्वी माध्वी को माधवी मधोः मुञ्जाटवी गाहमानो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्तकथाकारी प्रशुभानुसुतापतिः राधा प्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रीडाकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो दुरी यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामः त्रिरामो वनजोजयः फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मणीप्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदामशोभाढ्यो जालंधर विनाशनः शूरः सूर्यो मृतंडश्च भास्करो विश्वपूजितः रविस्तमोहावह्निश्च बाडवो बडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपंची पंचरूपश्च लता गुल्मश्च गोपतिः गंगा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा ताप्ती गंडकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वांगी सर्वलोचनः सुधामयो अमृतमयो योगिनी वल्लभः शिवः
बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लांगुली लांगलाश्रयः पारदः पावनो हंसो हंसारूढ़ो जगत्पतिः मोहिनी मोहनो मायी महामायी महामखी वृषो वृषा कपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसंभोगी शेषनागफणालयः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपालोचित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुरविधुर्धाता त्राता क्रूरपरायणः रोलं बीच हयग्रीवो वानरारिर्वनाश्रयः रोलं बीच हयग्रीवो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बकुष्ठविनाशनः रुक्मिणी हरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नंदो नंदी महानंदी मादी मादनकः किली मिली हिली गिली गोली गोलो गोला लयोंगुली गुग्गली मारकी शाखी बटः पिप्पलकः कृति लिच्छः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो नीलो लीनो भक्तिपरायणः हंसो नारायणो नीलो लीनो भक्तपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदद्रोब्धिरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायणप्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भावि भयापहः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी
सर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमारिर्यमनो यामी याम विधायकः पांशुली पांशुली पांशुः पाण्डुरर्जुनवल्लभः ललिता चंद्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बदरीश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवती सुतः अमरारिनिहन्ता च सुधासिन्धुर्विधुदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनंतो निर्गुणो नित्यो निर्विकल्पो निरंजनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुंदः परमेश्वरः क्षणावनिः सार्वभौमो वैकुंठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः संकर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शाङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविंदो नंदकायुधः वृंदावनचरः शौरिर्वेणुवाद्य विशारदः तृणावर्तान्तको भीमः साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारिर्नृकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो अप्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शांतो जगद्गुरुः अंतर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवांग लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चंद्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथ सौंदर्यो जगन्मोहन विग्रहः मंदस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनश्चाणुरान्ध्रनिषूदनः इन्दीवर्दलश्यामो बर्हिबर्हावतंसकः मुरलीनिनदाह्लादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रूर्युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवांशुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः
गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्य भीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमण सत्य भामा जाम्बवती प्रियः मित्रविन्दानाग्नजिति लक्ष्मण समुपासितः सुधाकर कुले जातो अनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः श्रीगोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदी मानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो अभयङ्करः प्रह्लादवरदः सत्यो देवपूज्यो भयंकरः। ओकार का प्रयोग करने पर भी अर्थ निकलेगा अभयंकरः, इसलिए पुनः ध्यान से सुने। प्रह्लाद वरदः सत्यो देवपूज्यः अभयंकरः। उपेन्द्र इंद्रावरजो वामनो बलिबंधनः। उपेन्द्र इंद्रावरजो वामनो बलिबंधनः। गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः। शेषपर्यंक शयनो वैनते यरथो जयी। अव्याहत बलैश्वर्य संपन्नः पूर्णमानसः। योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः। योगी हृतपंकजावासो योगमाया समन्वितंकजावासो योगी हृतपंकजावासो योगमाया समन्वितः। नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः। सुषुम्ना मार्गसञ्चारी देहस्यान्तरसंस्थितः। देहेन्द्रिय मनः प्राण साक्षी चेतः प्रसादकः। सूक्ष्मः सर्वगतो देही ज्ञानदर्पण गोचरः। तत्त्वत्रयात्मको व्यक्तः कुंडली समुपाश्रितः। ब्रह्मण्यः सर्वधर्मज्ञः शांतो दान्तो गतक्लमः। श्रीनिवासः सदानंदो विष्णुमूर्तिर
महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्त भुवनाधारः समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर नित्यमंगलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनामृतो नन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतश्च तस्करः गोपालकामिनी जारश्चौरजारशिखामणिः परञ्ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताघौ घनिकृन्तनः अपार करुणा सिंधुर भगवान भक्त तत्परः नंदादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमंगलदाता च सर्वकामप्रदायकः। स्वस्ति श्री गोपाल सहस्रनाम स्तोत्रम संपूर्णम। संप्रति उत्तरे भागे श्री गोपाल सहस्रनाम्नः महात्म्यम् इति श्री राधिकानाथ सहस्रनाम कीर्तनम स्मरणात् पापराशीनां खंडनम मृत्युनाशनम वैष्णवानां प्रियकरम महारोग निवारणम ब्रह्महत्यासुरापानम परस्त्री गमनम तथा परद्रव्यापहरणम परद्वेषसमन्वितं मानसं वाचिकं कायं यत्पापं पापसंभवं सहस्रनाम पठनात् सर्वं नश्यति तत्क्षणात्। महादारिद्र्ययुक्तो यो वैष्णवो विष्णुभक्तिमान् कार्तिक्यां संपठेद् रात्रौ शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमान् सुगन्धि पुष्पचन्दनैः पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च राधा ध्यानांकितो धीरो वनमाला विभूषितः शतमष्टोत्तरं देवी पठेन्नाम सहस्रकं चैत्रे शुक्ले च कृष्णे च कुहू संक्रांतिवासरे पठितव्यं प्रयत्नेन त्रैलोक्यं मोहयेत् क्षणात्। तुलसी मालया युक्तो वैष्णवो भक्ति तत्परः रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठेन्नाम सहस्रं च ततः सिद्धिः प्रजायते। महानिशायां सततं वैष्णवो यः पठेत् सदा देशान्तर्गता लक्ष्मीः समायाति न संशयः। त्रैलोक्ये च महादेवी सुन्दर्यः काममोहिताः मुग्धाः स्वयं समायान्ति वैष्णवं च भजन्ति ताः। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गर्भिणी जनयेत् पुत्रं कन्या विन्दति सत्पतिं राजानो वश्यतां यान्ति किं पुनः क्षुद्रमानवाः। सहस्रनाम श्रवणात् पठनात् पूजनात् प्रिये धारणात् सर्वमाप्नोति वैष्णवो नात्र संशयः। वंशीवटे चान्यवटे तथा पिप्पलकेथवा कदम्बपादपतले गोपालमूर्तिसन्निधौ यः पठेद् वैष्णवो नित्यं सयाति हरिमन्दिरं। कृष्णेनोक्तं राधिकायै मया प्रोक्तं
पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं मया त्वयि वरारोहे प्रोक्तमेतत्सु दुर्लभं गोपनीयं प्रयत्नेन न प्रकाश्यं कथंचन शठाय पापिने चैव लंपटाय विशेषतः न दातव्यं न दातव्यं न दातव्यं कदाचन देयं शिष्याय शांताय विष्णु भक्ति रताय च गोदान ब्रह्म यज्ञस्य वाजपेय शतस्य च अश्वमेध सहस्रं च फलं पाठे भवेद् ध्रुवं मोहनं स्तंभनं चैव मारणोच्चाटनादिकं यद्यद् वाञ्छति चित्तेन तत्तत् प्राप्नोति वैष्णवः एकादश्यां नरः स्नात्वा सुगन्धिद्रव्यतैलकैः आहारं ब्राह्मणं दत्त्वा दक्षिणां स्वर्णभूषितां ततः आरम्भकर्तास्य सर्वं प्राप्नोति मानवः शतावृत्तं सहस्रं च यः पठेद् वैष्णवो जनः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात् यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्पादि भूतयक्षाद्या नश्यन्ति नात्र संशयः श्रीगोपालो महादेवी वसेत् तस्य गृहे सदा गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितं स्वस्ति श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम महात्म्यम संपूर्णम श्री भगवते बालकृष्णाय नमः। श्री राधा रंग